पश्यन्तु सर्वे इदानीम् एकवारं तत्र स्वागतं। वयं विभक्तिपाठनं कुर्मः। इदानीम् अस्ति अत्र चतुर्थी विभक्तिः। अत्र चतुर्थी विभक्तिः। तो वयं चतुर्थी विभक्तिविषये चर्चां कुर्मः अद्य कक्षायाम्। अत्र यथा उदाहरणमाध्यमेन वयं पश्यामः। यथा भवन्तः पश्यन्तु, प्रधानमन्त्री छात्राय पुरस्कारं ददाति। प्रधानमन्त्री कस्मै पुरस्कारं ददाति? प्रधानमन्त्री छात्राय पुरस्कारं ददाति। छात्रः छात्राय, छात्र के लिए। प्रधानमंत्री कस्मै पुरस्कारं ददाति? प्रधानमंत्री छात्राय पुरस्कारं ददाति इति। अग्रे अग्रे भवन्तः पश्यन्तु, वृद्धा अथवा जननी भिक्षुकाय अन्नं ददाति। जननी कस्मै अन्नं ददाति? जननी भिक्षुकाय अन्नं ददाति, है ना। अग्रे पश्यन्तु, तथैव अग्रे वयं चर्चां कुर्मः। तो आगच्छति, एकक्षणं तिष्ठतु। चलतु। इदानीं पश्यन्तु, भिक्षुकः भिक्षुकाय, तथैव अस्ति अस्माकम्। अत्र वयं पदस्त्रे परिवर्तनं कुर्मः। अत्र प्रथमाविभक्तौ पदानि अथवा शब्दाः सन्ति। यथा शिष्यः शिष्याय। तो एतदनुगुणम् अधः एक शब्दाः सन्ति, तेषामपि वयं परिवर्तनं कुर्मः समेषामपि। तत्र छात्रः गायकः अर्चकः, है ना। आचार्यः भिक्षुकः अथवा शिक्षकः तंत्रज्ञः सुरेशः सूर्यः, एते एव शब्दाः। तत्र छात्रः छात्राय, है ना। गायकः गायकाय, आचार्यः आचार्याय, शिक्षकः, नमो नमः विशाल, शिक्षकः शिक्षकाय, तंत्रज्ञः तंत्रज्ञाय तंत्रज्ञाय, सुरेशः सुरेशाय, है ना। अग्रे किमस्ति? सूर्यः सूर्याय, तथैव जनकः जनकाय, अग्रजः अग्रजाय, रामचंद्रः रामचंद्राय, है ना। रामचंद्रः रामचंद्राय। अग्रे पश्यन्तु भवन्तः, तथैव अस्ति अस्माकं रामचंद्रः रामचंद्राय रामचंद्राय इति। अग्रे तथैव अस्ति, भवन्तः पश्यन्तु, महोदयः महोदयाय। तथैव अग्रे भवन्तः पश्यन्तु, तत्र दरिद्रः दरिद्राय, है ना। अग्रे अस्ति, भवन्तः पश्यन्तु किमस्ति तत्र, संपादकः संपादकाय, लेखकः लेखकाय, है ना। एतदेव अस्ति अस्माकं। तो यथा भवन्तः दृष्टवन्तः, बहु सरलमस्ति, कुत्रापि काठिन्यं नास्ति। अस्तु, चलतु। एकः सञ्जीवनी भगिनी एकवारं भवती पठतु, एकवारं पुनः सङ्गीता। अस्तु, धन्यवादः। वदतु वदतु। यस्य नाम सः वदिष्यति। वदतु। हम्म, सत्यं सत्यं। धन्यवादः अस्ति। चलतु अग्रे पश्यामः वयं। पर्याप्तम्, अभी पर्याप्त है। आगे की कक्षा में आप लोग को अवसर मिलेगा। इदानीं पश्यतु। धैर्य गोपाल सभी लोग म्यूट करें। अग्रे चलामः वयम्।
पश्यन्तु भ्रातरश्च भगिन्यः, सः शिक्षकाय ग्रन्थं ददाति। इदानीं वयं वाक्यरचनां कुर्मः। पदस्तरे वयं परिवर्तनं दृष्टवन्तः। अस्मिन् चक्रे वयं वाक्यस्तरे वयं किञ्चित् अभ्यासं कुर्मः। तत्र भवन्तः द्रष्टुं शक्नुवन्ति, यथा सः शिक्षकाय ग्रन्थं ददाति। प्रश्नः करणीयः चेत् सः सः कस्मै ग्रन्थं ददाति? सः शिक्षकाय ग्रन्थं ददाति। तथैव छात्रः छात्रः क्षम्यतां, सः छात्राय लेखनीं ददाति। सः कस्मै लेखनीं ददाति? सः छात्राय लेखनीं ददाति। अग्रे भवन्तः पश्यन्तु, सः रुग्णाय औषधं ददाति। सः कस्मै औषधं ददाति? सः रुग्णाय औषधं ददाति। अग्रे सः वैद्याय धनं ददाति। सः कस्मै सूचनां ददाति? सः आरक्षकाय सूचनां ददाति। अगला वाक्य है, सः मूर्खाय ज्ञानं ददाति। सः कस्मै ज्ञानं ददाति? सः मूर्खाय ज्ञानं ददाति। सः भिक्षुकाय सः कस्मै अन्नं ददाति? सः भिक्षुकाय अन्नं ददाति। वह भिक्षुक के लिए अन्न देता है। एवं अर्थः भवति। अत्र एकं वाक्यम् इतोपि, सः याचकाय दानं ददाति। सः कस्मै दानं ददाति? सः याचकाय दानं ददाति, है ना? याचकाय, याचकः एवं तत्र सम्यक् एव अस्ति। गोपाल भवान् पठतु, अनन्तरं सङ्गीतं पुनः पुनः। हाँ, तिष्ठतु तिष्ठतु, ये पठितवन्तः ते अधुना मा पठन्तु कृपया। हाँ, ये न पठितवन्तः। हम्म, हाँ, एक क्षणम् एक क्षणम्। इदानीं धैर्यः वदिष्यति, अनन्तरं श्लोकः पुनः। हाँ, अन्यथा एकः कश्चन वदति अथवा एकः। चलतु वदतु। धैर्यः तिष्ठतु, अन्य तिष्ठतु। चलतु। हाँ, वदतु वदतु। धन्यवाद धन्यवाद। एक क्षणम् एक क्षणं। सङ्गीता भगिनी बहुकाले यावत् हस्तम् उपरि कृतवती। सङ्गीताजी वदतु, अनन्तरं मीशिका भगिनी, उभौ अपि क्रमेण। भिक्षुकाय ददाति। चलतु। म्यूट् कुर्वन्तु। म्यूट् भवन्तु अधुना। मीशिकाजी अग्रे भवती वदिष्यति, चिन्ता नास्ति। हाँ, मित्रं मित्राय। एक क्षणं तिष्ठन्तु। इदानीम् आगतम् आगतम्। मित्रं मित्राय उपहारं ददाति। मित्राय उपहारं ददाति, है ना? मित्रं कस्मै उपहारं ददाति? धैर्य म्यूट करोतु। धैर्य म्यूट करें। मित्रं कस्मै उपहारं ददाति? मित्रं मित्राय उपहारं ददाति। चलतु। अत्र कस्मै इति किसके लिए? उपहारं ददाति, मित्राय उपहारं ददाति। चलतु। तथैव मित्रं मित्राय, भवनं भवनाय, पठनं पठनाय, चित्रं चित्राय, वस्त्रं वस्त्राय, मधुरं मधुराय, यन्त्रं यन्त्राय,
विमानं विमानाय, धावनं धावनाय, दर्शनं दर्शनाय, आभूषणम् आभूषणाय, संगणकं संगणकाय, युद्धं युद्धाय, प्रवचनं प्रवचनाय, है ना? स्नानं स्नानाय। तत्र भवन्तः जानन्ति एव यथा अत्र नपुंसकलिङ्गपदस्य अथवा शब्दस्य अपि तत्र यथा रामसदृशपुल्लिङ्गवत् एव रूपाणि भवन्ति। केवलं प्रथमा द्वितीया विभक्तौ परिवर्तनं भवति नपुंसकलिङ्गशब्दे। तृतीया विभक्तितः सप्तमी पर्यन्तं यथा पुल्लिङ्गशब्द रामशब्दस्य रूपः तथैव एते अपि चलन्ति, है न? अतः अग्रे चलामः किञ्चित्, भवन्तः पश्यन्तु। हाँ, मीशिका जी एकवारं भवती पठतु। भवती एव केवलम् एकवारं पठतु। अस्तु, धन्यवादः। चलतु अग्रे चलामः। अद्य शैत्यम् अद्य शैत्यम् अधिकमस्ति न वा? है न? चलतु। ठण्ड्, शैत्यम् इत्युक्ते ठण्ड् अधिकमस्ति, है न? चलतु अग्रे चलामः। हाँ, शैत्यम् इत्युक्ते ठण्ड् ज़्यादा, ऐसा ठण्ड्। किं भवतां सर्वेषां गृहे नास्ति वा? चलतु। अच्छा, भवत्याः गृहे नास्ति ठण्ड्, शैत्यं न। शैत्यं महाराष्ट्रे तु शैत्यमिति न भवति। उष्णता भवति न। हा, अस्तु चलतु। अहं तत्र धूम इति शब्दः भवति, धूमज्यो तत्र धूमशब्दाः अपि आगच्छन्ति। यथा कोहरा निमित्तं कदाचित् तस्य अपि प्रयोगं वयं कर्तुं शक्नुमः। यथा बादल्। हाँ, चलतु, इदानीं नास्ति, प्रातः भवति, चिन्ता नास्ति। अहं अथ सञ्जीवनी भगिनी तु महाराष्ट्रे निवसति, अतः तत्र तु नास्ति इति अहं जानामि। तो भवत् भवत्यौ द्वौ तत्रैव निवसतः। अस्तु, सम्यक्, शोभनम्। अग्रे, अहं मित्राय द्विचक्रिकां ददामि। इदानीम् आगतमस्ति, वाक्यरचनां वयं कुर्मः। अहं कस्मै द्विचक्रिकां ददामि? अहं मित्राय द्विचक्रिकां ददामि। तथैव अस्ति अस्माकं, भवन्तः पश्यन्तु अत्र, भवन्तः अत्र पश्यन्तु। अहं कस्मै मूर्तिं ददामि? अहं मन्दिराय मूर्तिं ददामि। अग्रे अस्ति तथैव, अहं कस्मै शिबिरं क्षम्यताम्, अहं कस्मै अनुदानं ददामि? अहं शिबिराय अनुदानं ददामि। अहं कस्मै वचनं ददामि? अहं संस्कृताय वचनं ददामि, है न? तो संस्कृतं संस्कृताय। तथैव अहं कस्मै सूचनां ददामि? अहं राष्ट्राय सूचनां ददामि, मैं राष्ट्र के लिए सूचना देता हूँ। अहं कस्मै कस्मै औषधं ददामि? अथवा अहं कस्मै मूल्यं ददामि? अहम् औषधाय मूल्यं ददामि, ऐसा। अहं कस्मै समयं ददामि? अहं गृहाय समयं ददामि। अहं कस्मै रूप्यकं ददामि? अहं पुस्तकाय रूप्यकं ददामि, मैं पुस्तक के लिए पैसा देता हूँ, ऐसा। समीचीनमस्ति। तो एतद् वयं कर्तुं शक्नुमः, चिन्ता नास्ति। अरुणः अस्ति खलु, अरुण गर्ग इति। हाँ, पठतु पठतु।
अस्तु स्वागतं। पुस्तकाय रूप्यकं ददामि। अस्तु अरुणः, चलतु अग्रे चलामः। हाँ हाँ, पुनः एक क्षणं भगिनि, अग्रिमे अवसरे, अग्रिमे एवमस्ति न, यदा बहुवारं पठामः चेत् पाठ्यक्रमः किञ्चित् अग्रे शनैः शनैः गच्छति, है न? तो प्रत्येकस्मिन् वारे वयं कश्चन एकस्मिन् अ, एकस्मै अवसरं दद्मः, अथवा एकस्य अथवा द्वित्राः छात्राः पठन्ति प्रत्येकस्मिन् चक्रे, तो अस्माकम् अभ्यासमपि भवति, पुनः सर्वे पठितुमपि शक्नुवन्ति। चलतु। छात्रः शिक्षिकायै शिक्षिकायै फलं ददाति। छात्रः कस्यै फलं ददाति? छात्रः शिक्षिकायै फलं ददाति। कस्यै इति किसके लिए? स्त्रीलिङ्गे चतुर्थी विभक्तौ यदा वयं प्रश्नं कुर्मः, तो तत्र कस्यै कस्यै इति कृत्वा वयं प्रश्नं कुर्मः। यथा छात्रः शिक्षिकायै फलं ददाति। कस्यै फलं ददाति? शिक्षिकायै फलं ददाति। तथैव वयम् अग्रे चलामः। भवन्तः पश्यन्तु छात्राः, बान्धवाः च। कुलपतिः कस्यै प्रमाणपत्रं ददाति? कुलपतिः छात्रायै प्रमाणपत्रं ददाति, है न? अग्रे इदानीं तथैव वयं पदानाम् अभ्यासं कुर्मः। स्त्रीलिङ्गे शब्दाः सन्ति, यथा रूपा, रूपायै। अच्छा, एतदनुगुणम् अधः ये केऽपि शब्दाः आयान्ति, तेषामपि वयं परिवर्तनं कर्तुं शक्नुमः। बालिका, बालिकायै। वैद्या, वैद्यायै। धाविका, धाविकायै। लेखिका, लेखिकायै। गायिका, गायिकायै, है ना? अग्रे पश्यन्तु, तत्र मल्लिका, मल्लिकायै, है ना? और अग्रे सेविका, सेविकायै, है ना? अग्रे पश्यन्तु, छात्रा, छात्रायै। तथैव शिष्या, शिष्यायै। महिला, महिलायै। अनुजा, अनुजायै। और अग्रे अस्ति शिक्षिका, शिक्षिकायै। क्रीडिका, क्रीडिकायै। एतदस्ति। तो इदानीं गीता भगिनी पठतु। गीता जी, भवती पठतु। हाँ हाँ हाँ, अत्र चतुर्थी विभक्ति अस्ति, चतुर्थी, है ना? पश्यन्तु इदानीं, भवती बालिकायै, भवती बालिकायै क्रीडनकं ददाति। भवती कस्यै क्रीडनकं ददाति? भवती बालिकायै क्रीडनकं ददाति। अत्र स्त्रीलिङ्गे वयं वाक्यरचनाम् इदानीं कुर्वन्तः स्मः। स्त्रीलिङ्ग में हम लोग वाक्य रचना कर रहे हैं। कर्तुम् अग्रे चलामः। भवती कस्यै, कस्यै उपायनं ददाति? तो भवती वैद्यायै उपायनं ददाति। अग्रे अस्ति तथैव, भवती कस्यै पदकं ददाति? भवती धाविकायै पदकं ददाति। धाविका इत्युक्ते दौड़ने वाली, कोई ऐसा धाविका अस्ति न, जैसे धावका भवति न, दौड़ने वाला, वैसे धाविका दौड़ने वाली। तो धाविकायै पदकं ददाति। पदकम इत्युक्ते भवति यत् मेडल भवति न, कोई पदक होता है। तो भवती लेखिकायै राङ्कवं ददाति। भवती कस्यै राङ्कवं ददाति? भवती लेखिकायै राङ्कवं ददाति। भवती कस्यै वाद्यं ददाति? भवती गायिकायै वाद्यं ददाति। भवती कस्यै फलं ददाति? भवती रूपायै फलं ददाति। भवती कस्यै पुष्पं ददाति? भवती मल्लिकायै पुष्पं ददाति, है ना? अग्रे भवन्तः पश्यन्तु तथैव, नायिकायै मालां ददाति। कस्यै मालां ददाति? भवती नायिकायै मालां ददाति इति, है ना? अतः तो चतुर्थी विभक्तौ तत्र स्त्रीलिङ्गे आकारान्त शब्दे, यथा बालिका, बालिकायै, यै यै इति कृत्वा वयं यदि योजयामः, तो तथापि अस्माकं सिद्धं भविष्यति। यथा वैद्यायै, धाविकायै, लेखिकायै, गायिकायै, है न, रूपायै, मल्लिकायै इति वयं वक्तुं शक्नुमः। चिन्ता नास्ति। तो अग्रे वयं चलामः बान्धवाः। भ्रातरश्च भगिन्यः पश्यन्तु। इदानीं चलतु। अच्छा,
कः अभ्यासं करिष्यति इदानीं? कश्चन अभ्यासं कर्तुम् इच्छति वा? हस्त हस्तम् उपरि कुर्वन्तु, अहं नाम वदामि। धन्यवाद। नीतेश्वरः, नीतेश्वर मिश्रा, भवान् पठतु। क्रीडनकं ददाति। अस्तु, समीचीनमस्ति। बहु बहु धन्यवादः। अग्रे वयं चलामः। अन्य लोगों के लिए आगे पुनः। अच्छा, पठतु पठतु शीघ्रं। तो अत्र स्पष्टमस्ति, अग्रे चलामः वा? अस्तु, इदानीं स्क्रीन् उपरि पश्यन्तु भवन्तः। तत्र पुत्री जनन्यै पुष्पं ददाति। पुत्री कस्यै पुष्पगुच्छं ददाति? पुत्री जनन्यै पुष्पगुच्छं ददाति। कारणमस्ति, ईकारान्त स्त्रीलिङ्गशब्दाः सन्ति। तो तेषां शब्दानाम् अपि वयं तथैव कुर्मः यथा आकारान्तशब्दानां परिवर्तनं चतुर्थी विभक्तौ कृतवन्तः, तथैव ईकारान्तशब्दाः अपि तत्र भवन्ति। यथा यथा इदानीं पश्यतु, भ्राता भगिन्यै उपहारं ददाति। भ्राता कस्यै उपहारं ददाति? भ्राता भगिन्यै उपहारं ददाति। अग्रे पश्यन्तु। इदानीम् इदानीमस्ति जननी जनन्यै, भगिनी भगिन्यै, पुत्री पुत्र्यै, रोगिणी रोगिण्यै, गृहिणी गृहिण्यै, है न? तत्रापि वयं बहु किमपि न कुर्मः, यथा यै इति योजयामः अन्तिमे। तथैव सखी सख्यै, दामिनी दामिन्यै, नलिनी नलिन्यै नलिन्यै, अग्रे शालिनी शालिन्यै, प्राची प्राच्यै, मीनाक्षी मीनाक्ष्यै, गार्गी गार्ग्यै, अग्रे माधुरी माधुर्यै, मालिनी मालिन्यै, अग्रे स्वामिनी स्वामिन्यै। चलतु, अग्रे चलामः। श्लोक भवान् पठतु। अस्तु, म्यूट् अस्ति। चलतु, अग्रे चलामः। इदानीं वाक्यरचनां कुर्मः। भवान् जनन्यै शाटिकां ददाति। भवान् कस्यै शाटिकां ददाति? भवान् जनन्यै शाटिकां ददाति। भवान् कस्यै आभूषणं ददाति? भवान् भगिन्यै आभूषणं ददाति। भवान् कस्यै गुलिकां ददाति? भवान् रोगिण्यै गुलिकां ददाति। भवान् सख्यै करवस्त्रं ददाति। भवान् कस्यै करवस्त्रं ददाति? भवान् सख्यै करवस्त्रं ददाति। भवान् नलिन्यै पुस्तकं ददाति। भवान् कस्यै पुस्तकं ददाति? नलिन्यै पुस्तकं ददाति। भवान् प्राच्यै पत्रिकां ददाति। कस्यै पत्रिकां ददाति? प्राच्यै पत्रिकां ददाति। गार्ग्यै, भवान् गार्ग्यै घटीं ददाति। भवान् मालिन्यै वस्त्रं ददाति, है न? चलतु, अग्रे पश्यामः वयं। तो एतदेव अस्ति। अस्तु, चलतु। हाँ, कौशलेन्द्र पठतु।
धन्यवादः अस्ति। अग्रे चलामः। इदानीं भवन्तः पश्यन्तु फलानां नामानि वयं पठामः। उत्तरप्रदेशसंस्कृतसंस्थानं लखनौ। फलानां नामानि। एक क्षणं भवन्तः तिष्ठन्तु। जानामि स्क्रीन् न दृश्यते। तथैव तु एतत् कृतमस्ति। किञ्चित् वक्तुं। वदन्तु। अरे, वदतु। विना दृष्ट्वा। हा, अहं भगिन्यै प्रसादं ददामि। बहु सुन्दरं, समीचीनम्। अग्रे। हा, पर्याप्तं पर्याप्तं। म्यूट् कुर्वन्तु इदानीं। चलतु, इदानीं स्क्रीन् आगतं खलु। सेवफलम्। हा, फलानां नामानि पठामः। सेवफलम्। एतदस्ति किमस्ति? जाम्बीरफलं। जाम्बीरफलम्। अग्रे। वादामं। किमस्ति? वादामम् इति। प्रायः बहवः खादन्ति एव। अग्रे पश्यतु। इदानीमस्ति मधुकर्कटी। मधुकर्कटी। अग्रे इदानीं कदलीफलं। किमस्ति? कदलीफलम्। अग्रे भवन्तः पश्यन्तु तथैव। आम्रं। किमस्ति? आम्रम्। एतत् किमस्ति? द्राक्षा अथवा द्राक्षाफलमपि वयं वक्तुं शक्नुमः। अग्रे पश्यन्तु कीवीफलं। है न? पुनः पश्यतु कलिङ्गं। कलिङ्गम्। इदानीं पश्यतु रक्ताङ्गः। रक्ताङ्गः। इदानीं तत्र बदरीफलम्। इदानीं किमस्ति? लीचिकां। लीचिकां। है न? किमस्ति? लीचिकां। तु लीचिकम् अस्ति। हा, पेरुफलं। स्क्रीन् अस्ति, चिन्ता नास्ति। नारङ्गम्। नारङ्गम्। अनानासः। खर्बूजम्। खरबूजम्। इदानीम् एकां कथां वयं शृणुमः। एक कथा हम लोग सुनेंगे। नील श्रृगालः की कथा को हम लोग वाचन करेंगे। इदानीं कस्मिंश्चित् अरण्ये एकः शृगालः निवसति स्म। पुनः तत्र सः एकदा स्वेच्छया नगरोपान्ते भ्रामयन् कुक्कुरेभ्यो भीतः रजकस्य नीलभाण्डे पतितः। ऐसा। किं जातम् अग्रे? तदा ततो असौ वनं गत्वा आत्मानं नीलवर्णम् अवलोक्य, हा, नीलवर्णम् अवलोक्य अचिन्तयत् अहम् इदानीम् उत्तमवर्णः। अस्तु कौशलेन्द्रः, भवान् कथां पठितुम् इच्छति वा? हा, पठतु। भवान् पठतु, बालकः पठतु, अग्रे कारयतु। हा, अग्रे। व्यवहारः, कार्यः। अग्रे वदतु। अस्तु। अग्रे।
स्वभावात् सह शब्दम् अकरोत्। अग्रे। हम्म। कथायाः भावः भवन्तः ज्ञातवन्तः खलु? एक लाइन मध्ये हिन्द्यां वदन्तु। यस्य स्वभावः जातिः यादृशी सः तादृशः भवति एव, है ना? किञ्चित् यत् एवं संस्कृतभाषायाम् अस्माकम् एकं श्लोकमपि वर्तते, है ना? किमस्ति? अ, तत्र भवन्तः कदाचित् जानन्ति एव, है ना? तेषां या संस्कृतिः अस्ति, तो जनाः किं कुर्वन्ति? संस्कृतितः बहु दूरे गच्छन्ति, है ना? तो तेषां किं भवति इदानीं? तो यदा यत्र वयं गच्छामः तत्तु वयं प्राप्त कर्तुं न शक्नुमः, किन्तु यदस्माकम् अस्ति तदपि वयं त्यक्त्वा अग्रे गच्छामः। तो तथैव अस्ति, या अस्माकमस्ति न, यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा, तथैव अस्ति कि वयं यदस्माकं स्वभावः, अस्माकं प्रकृतिः, यदस्माकं मूलं, तत् कदापि वयं न त्यजामः, तत् सर्वथा वयम् अङ्गीकुर्मः, है न? सर्वथा अङ्गीकुर्मः। तथैव वरमस्ति अस्माकं कृते। अग्रे चलामः। इदानीं संख्यावाचनमस्ति, तो संख्यावाचने तु भवन्तः निपुणाः एव सन्ति, है न? यथा एकविंशतिः तः अग्रे वयं चलामः। एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः, पञ्चविंशतिः, षड्विंशतिः, सप्तविंशतिः, अष्टाविंशतिः, नवविंशतिः, त्रिंशत्, एकत्रिंशत्, द्वात्रिंशत्, त्रयस्त्रिंशत्, चतुस्त्रिंशत्, पञ्चत्रिंशत्, षट्त्रिंशत्, सप्तत्रिंशत्, अष्टात्रिंशत्, नवत्रिंशत्, चत्वारिंशत् इति अग्रे वयं चलामः। चलतु। एतत् सङ्ख्यावाचनाय भवन्तः उत्सुकाः सन्ति। एकः कश्चन सङ्ख्यां पाठयतु, पुनः वयम् अग्रे चलामः। नि- नितेश्वरः। चलतु। इदानीं वयम् एकम्, अस्तु, चलामः। म्यूट् कुर्वन्तु। हा, इदानीं वयम् एकं किं कुर्मः, अत्र एकं वयं श्लोकं पठामः। इदानीं सर्वे म्यूट् भवन्तु। अत्र एकं सुभाषितं वयम् इदानीं शृणुमः। एतद् आनन्ददायकं सुभाषितमस्ति, अस्माकं जीवनस्य कृते अस्ति। अतः प्रथमेनार्जिता विद्या, द्वितीयेनार्जितं धनं, तृतीयेन कर्म। तो यथा अस्माकमस्ति, प्रथमे नार्जिता विद्या, यथा प्रथमे इत्युक्ते येन मनुष्येण प्रथमे वयसि विद्यार्जनं न कृतं, तथा जीवनस्य द्वितीयवयसि अपि, द्वितीयावस्थायामपि, अर्थात् यौवनाकाले धनार्जनं न कृतं, तृतीयावस्थायां च धर्मः न अर्जितः, स वृद्धावस्थायां किं करिष्यति, अर्थात् किमपि न कर्तुं शक्यते। इत्युक्ते
प्रथमे तु विद्या अर्जनं करणीयं। प्रथम अवस्थायां प्रथमे वयसि विद्यार्जनं निश्चयेन वयं कुर्मः। पुनः द्वितीये वयं धनार्जनं कुर्मः। तृतीये वयं धर्मार्जनं कुर्मः। चतुर्थ अवस्थायां वयं यदि एतत् सर्वं न कुर्मः चेत् चतुर्थे वयं किं कुर्मः? अतः वक्तुं कामोऽस्मि। अत्र वयं वक्तुं शक्नुमः यत् यद् अस्माकम् अस्ति तो तो तद् वयं कुर्मः। अस्तु। यथा इदानीं विद्यार्जनं चलति, तो इदानीं यदा कदाचित् भवन्तः धर्मादिकं कार्यं न कुर्वन्ति चेत् कापि समस्या नास्ति। किन्तु पश्यतु, यदा भवन्तः धर्मादिकार्यं कर्तुं भवतां वयसि अस्ति, तो अथवा अवस्था अस्ति, तदानीं भवन्तः यदि न कुर्वन्ति चेत् समस्या अस्ति। अतः इदानीं विद्यार्जनं यदि भवन्तः न कुर्वन्ति, यदा वयं विद्यार्जनं न कुर्मः प्रथमे वयसि, ते चेत् सम्यक् नास्ति। किमस्ति, अस्माकं कार्यमेव अस्ति, एतदेव मुख्यं। केवलं विद्यार्जनं कुर्मः, द्वितीयं किमपि अन्यं न कुर्मः। तथैव द्वितीये धनं, तृतीये धर्मः, चतुर्थे वयम् एतत् कार्यं कुर्मः। चलतु अद्य वयं समापयामः। यथा भवन्तः